नमोऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाघवे सेनान्ये दिशाम् च पतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः तस्मिन् चराय देवसेनाम् पतये नमो नमः बभ्रुषाय विन्ध्यासिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने भट्टानाम् पतये नमो नमः भवस्य हेत्यै जगताम् पतये नमो नमः रुद्राय तथा क्षेत्राणाम् पतये नमो नमः सूताय हन्याय वनानाम् पतये नमो नमो रोहिताय स्तपतये वृक्ष